सिजल सरस्वती वंदनां करोतु। या कुन्देन्दु तुषारहारधवला या शुभ्रवस्त्राविता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करः प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःसे सजाडापहा शुक्लां ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधते पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। बहु सम्यक्, बहु शोभनम्। अग्रे तत्र संस्कृतभारत्याः ध्येयमन्त्रस्य गानम् अद्य पीयूषः करिष्यति। पीयूषः बहुदिनानन्तरम् आगतवान् वर्तते। पीयूषः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं वन्दे संस्कृतमातरम्। बहु सम्यक्। सर्वेभ्यो नमो नमः। पुनः एकवारं मध्ये एकं गीतं नमो नमः। मध्ये एकं गीतं भविष्यति अर्धहोरानन्तरं। तर्हि गौरवमहोदयं निवेदये यत् कक्षायाः प्रारम्भं कुर्वन्तु भवन्तः। धन्यवादः। जी। श्रेष्ठाः संस्कृतानुरागिणः, अस्माकं संस्कृतभारत्याः पाठ्यबिन्दूनां पाठनम् अस्माभिः क्रियते। अस्मिन् एव क्रमे अस्माकं अद्य द्वितीयं दिनम् अस्ति। इत्युक्ते द्वितीयस्य दिनस्य पाठ्यक्रमम् अद्य वयम् आरम्भं कुर्मः। तर्हि साक्षात् विषये गच्छामः। दृश्यते खलु? दृश्यते? आं महोदय। आं महोदय। अस्तु, अत्र प्रारम्भे पश्यन्तु सर्वे। स्क्रीन्शाट् अपि कर्तुं शक्यन्ते भवद्भिः। बालकः, बालकः, वैद्यः, बालकः, वैद्यः, अश्वः, बालकः, वैद्यः, अश्वः, कन्दुकः, कन्दुकः, बालकः, वैद्यः, अश्वः, कन्दुकः, स्यूतः, स्यूतः, अग्रे चषकः, स्यूतः,
चषकः वृक्षः चषकः वृक्षः चमसः वृक्षः चमसः कंडोलः कंडोलः अग्रे दीपः दीपः कश्चन बालकः पठतु आरम्भतः आशीषः आशीषः पठतु आं महोदय बालकः वैद्यः अश्वः कन्दुकः स्यूतः चषकः वृक्षः चमसः कंडोलः दीपः महोदय कंडोलः अर्थं किम् डब्बा भवति यत् स्नानं करोति वस्त्रादिकं क्षालनं यत्र भवति न यस्मिन् पात्रे आं महोदय तदेव पात्रमस्ति अस्तु अग्रे चलामः पश्यन्तु सर्वे वैद्या वैद्या बालिका बालिका उत्पीठिका अत्र दीर्घ इकारः अस्ति अस्तु उत्पीठिका वैद्या बालिका उत्पीठिका पेटिका अवकरिका अवकरिका वैद्या बालिका उत्पीठिका पेटिका अवकरिका स्थालिका स्थालिका साटिका छूरिका छूरिका नर्तकी नर्तकी जननी नर्तकी जननी कूपी कूपी घटी दूरवाणी दूरवाणी द्रोणी द्रोणी करतरी करतरी काचित् बालिका पठतु लकी आं महोदय वैद्या बालिका उत्पीठिका उत्पीठिका पीठिका अवकारिका स्थालिका नर्तकी जननी कूपी दूरवाणी करतरी लकी शाटिका छूरिका न रोचते किं भवत्यै अस्तु भगिनी बहु सम्यक् उत्तमं बहु सम्यक् अग्रे चलामः अत्र पश्यन्तु सर्वे छत्रम् अत्र ध्यानं सर्वे यच्छन्तु यत् पुल्लिङ्गशब्दः प्रथमे पृष्ठे आसीत् द्वितीये पृष्ठे स्त्रीलिङ्गशब्दः द्वितीये पृष्ठे नपुंसकलिङ्गशब्दः इति तु अवगच्छन्ति सर्वे छत्रं छत्रं क्रीडनकं क्रीडनकं मित्रं छत्रं क्रीडनकं मित्रं वस्त्रं वस्त्रं शीतकं शीतकं पुष्पं फलं पुष्पं फलं पर्णं पुष्पं फलं पर्णं पर्णं व्यजनं व्यजनं वाहनं वाहनं पठतु कोऽपि अंकिता अंकिता अस्ति किम् अंकिता आगता वर्तते न वा तर्हि प्रीति
हाँ महोदय। छत्रम, क्रीडनम, मित्रम। क्रीडनकं प्रीति सम्यक्तया पठतु। छत्रम, क्रीडनकम, मित्रम, वस्त्रम, पीतकम, पुष्पम, फलम, पर्णम, व्यंजनम, व्यजनम, वाहनम। शोभनम्। अस्तु उत्तमं भगिनी, अग्रे चलामः। हरि ओम महोदय। आं महोदय। क्रीडनकम् अर्थं किं महोदय? खिलौना। खिलौना। आमां जी महोदय। भवति न? जी महोदय। भवति। अस्तु महोदय। अत्र प्रथमे चित्रे पश्यन्तु। बालकः बालकः बालकः। द्वितीये चित्रे पश्यन्तु। बालकः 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 बालकाः बालकाः बालकः बालकाः बालकः बालकाः बालकः बालकाः। सैनिकः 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 सैनिकाः सैनिकः सैनिकाः। बालकः बालकाः सैनिकः सैनिकाः। स्पष्टं खलु? अग्रे प्रथमे चित्रे पश्यन्तु। वैद्यः वैद्यः। द्वितीये चित्रे पश्यन्तु। वैद्यः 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 वैद्याः वैद्याः वैद्यः वैद्याः। वदन्तु सर्वे। वैद्यः वैद्याः। वैद्याः। आम्। किमस्ति कि सर्वे एकेन सार्धं वक्तुं न पारयन्ति न, तर्हि म्यूट् अस्ति, म्यूट् कृत्वा वदन्तु। वैद्यः वैद्याः। अग्रे चलामः। पाचकः पाचकः पाचकः। द्वितीये चित्रे पाचकः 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 पाचकाः पाचकाः पाचकः पाचकाः। अस्तु अग्रे चलामः। अत्र किं भिन्नं वर्तते आशीषः? अस्तु महोदय। कः वक्तुं शक्यते? पाचकः मतलब रसोइया। नहीं, तत्र भिन्नं किं वर्तते? अत्र यथा अत्र पश्यतु, पाचकः पाचकाः, तत्र किं भिन्नं वर्तते द्वयोः मध्ये? रसोइया अर्थम रसोइया भवति महोदय। अच्छा, ना महोदय। कौन बता दे? पाचकः मतलब एक पाचक और पाचकाः मतलब बहुत सारे पाचक। बहुत सारे पाचक। उत्तमम्। अग्रे सर्वे अवगच्छन्ति, चिन्ता मास्तु। अत्र सामग्री अस्ति। वृक्षः। प्रथमे चित्रे पश्यन्तु। वृक्षः। द्वितीये चित्रे वृक्षः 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 इति। वृक्षाः वृक्षः वृक्षाः वृक्षः वृक्षाः। स्यूतः स्यूतः स्यूताः स्यूतः स्यूताः। वृक्षः वृक्षाः स्यूतः स्यूताः। अत्र सर्वे पश्यन्तु। किमासीत् वचनभेदः? एकवचनं बहुवचनम्। एकः अस्ति चेत् आरक्षकः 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 इत्युक्ते पुलिस् सिपाही भवति न,
आरक्षकः आरक्षकाः अर्चकः अर्चकः अर्चकाः। अग्रे कोऽपि पठतु। मुस्कान छात्रः छात्राः मार्गः मार्गाः आसन्दः आसन्दाः ग्रामः ग्रामाः। शोभनं। महोदय अत्र कति जनाः सन्ति? अत्र 16 जनाः सन्ति। सर्वेषां नामानि एकवारं भवान् स्वीकरोतु। अहं वदामि वाक्यम् एकवचने वदिष्यति बहुवचने वदिष्यति सः। सम्यक्। अहं शब्दं वदामि। महोदय हा अर्चकः इत्युक्ते पुजारी। आमां सत्यं। महोदय नाम वदतु महोदय। यथा अहं वदामि छात्रः तो सः वदेत् छात्रः छात्राः। अहं वदामि मार्गः सः वदेत् मार्गः मार्गाः। एवम्। अस्तु। प्रवीणः अस्ति? प्रवीणः हाँ अस्ति। वदतु भो। छात्रः प्रवीणः बहुवचने किं भवति? छात्राः। छात्रः अपि वदतु छात्राः अपि वदतु। एकवचनमपि बहुवचनमपि। युवकः ज्योत्स्ना। हरि ओम्। एकवचनमपि वदतु। युवकः किमान्? युवकाः। एवम्। आमां युवकः युवकाः। शोभनम्। अस्तु। पुरुषः ज्योत्स्ना। पुरुषः पुरुषाः। चषकः साक्षी। चषकः चषकाः। दीपः कोमल। दीपः दीपाः। पाठः गणेशः। अस्तु। लकी। महोदय पाठः पाठाः। शोभनं। देवालयः मुस्कान। हाँ भवती पुनः वदतु। लकी। देवालयः देवालयाः। आम्। कार्यालयः सीजल। कार्यालयः कार्यालयाः। आम्। मार्गः पीयूषः। मार्गः मार्गाः। प्रश्नः आशीषः। प्रश्नः एक प्रश्न प्रश्नाः बहुत सारे प्रश्न हैं। भारतीयः मुस्कान। भारतीयाः। रजकः साधना। रजकः रजकाः। सुधाखण्डः लक्ष्मी। सुधाखण्डः सुधाखण्डाः। घटः लकी। क्या महोदय फिर से बोलिएगा, एक बार नहीं सुन पाए। घटः घटः घटाः। वाह। आम्। सर्वेषाम् अभवत् महोदय? हाँ अभवत्। बहु सुन्दरम्। अग्रे चलामः। अत्र पश्यन्तु प्रथमे चित्रे शिक्षिका शिक्षिका द्वितीये चित्रे शिक्षिकाः शिक्षिका शिक्षिकाः अधः छात्रा छात्राः शिक्षिका शिक्षिकाः
छात्रा छात्राः माला प्रथमे चित्रे पश्यन्तु सर्वे माला द्वितीये मालाः माला मालाः अधः पेटिका पेटिका द्वितीय चित्रे पश्यन्तु पेटिका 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 पेटिकाः पेटिका पेटिकाः अत्र अस्मिन्नेव चित्रे कोऽपि वदतु प्रथमे चित्रे किमस्ति लकी माला माला मालाः अधः किमस्ति साधना साधना वदतु पेटिका पेटिकाः पेटिका द्वितीय चित्रे पेटिकाः रोहनम् अग्रे चलामः अत्र पश्यन्तु वैद्या वैद्या वैद्याः स्त्रीलिङ्गे अस्ति न वैद्या वैद्याः आरक्षिका आरक्षिकाः महिला महिलाः स्थालिका स्थालिकाः पेटिका पेटिकाः शाटिका शाटिकाः अस्तु एकवारं कोऽपि पठतु शीघ्रम् सीजल वैद्या वैद्याः आरक्षिका आरक्षिकाः महिला महिलाः स्थालिका स्थालिकाः पेटिका पेटिकाः शाटिका शाटिकाः उत्तमम् अग्रे चलामः अस्तु इदानीम् अभ्यासः महोदय भवान् नाम वदतु अहं शब्दं वदामि शीघ्रं महोदय हाँ तत्र वदतु शब्दाः ओ छात्रा छात्रा ज्योत्स्ना छात्राः एकवचनमपि अहं वदामि एकवचनं न तर्हि एकवचनमपि वदतु छात्रा अनन्तरं बहुवचनं छात्राः शिक्षिका साक्षी शिक्षिका शिक्षिकाः मापिका कोमल मापिका मापिकाः नौका पीयूषः नौका नौकाः कपाटिका आशीषः कपाटिका कपाटिकाः रोटिका ज्योत्स्ना रोटिका रोटिकाः पाचिका प्रवीणः पाचिका पाचिकाः मशकवर्तिका गुंजन वर्तिका वर्तिकाः अग्रे पादरक्षा गुंजन पादरक्षा पादरक्षाः छुरिका दिव्या छुरिका छुरिकाः गंधवर्तिका लकी
गन्धवर्तिका गन्धवर्तिकाः हाँ सर्वेषां जातं महोदय। हाँ नहीं इतोपि अस्तु पेटिका साधना पेटिका पेटिकाः हाँ संचालिका मुस्कान संचालिका संचालिकाः गायिका सविता अस्तु लक्ष्मी गायिका गायिका सेविका ज्योति अस्तु ज्योति तु सम्प्रति आगता वर्तते अस्तु अभवत् महोदय अग्रे शोभनम् उत्तमम् अग्रे चलामः। अत्र प्रथमे चित्रे पश्यन्तु सर्वे जननी जननी द्वितीय चित्रे पश्यन्तु जननी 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 जनन्यः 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 जननी प्रथमे चित्रे जननी द्वितीये जनन्यः जननी जनन्यः जननी जनन्यः द्वितीय चित्रे पुत्री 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 पुत्र्यः पुत्री पुत्र्यः पुत्र्यः जननी जनन्यः पुत्री पुत्र्यः अग्रे नर्तकी नर्तकी द्वितीय चित्रे पश्यन्तु प्रथमे किमस्ति नर्तकी द्वितीय नर्तकी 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 नर्तक्यः नर्तक्यः नर्तकी नर्तक्यः जननी जनन्यः पुत्री पुत्र्यः नर्तकी नर्तक्यः तपस्विनी तपस्विनी प्रथमे चित्रे तपस्विनी तपस्विन्यः प्रथमे चित्रे किं तपस्विनी द्वितीये तपस्विन्यः नर्तकी नर्तक्यः तपस्विनी तपस्विन्यः अस्तु अग्रे पश्यन्तु प्रथमे चित्रे पश्यन्तु सर्वे द्रोणी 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 द्वितीये पश्यन्तु द्रोणी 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 द्रोण्यः द्रोण्यः द्रोणी द्रोण्यः माइक म्यूट कृत्वा सर्वे वदन्तु द्रोणी द्रोण्यः द्वितीये अधः अस्ति लेखनी लेखनी अंतिमे चित्रे पश्यन्तु लेखनी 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 लेखन्यः लेखन्यः द्रोणी द्रोण्यः लेखनी लेखन्यः द्रोणी द्रोण्यः लेखनी लेखन्यः अग्रे चलामः अत्र पश्यन्तु एकवचनं बहुवचनम् एव अस्ति अंकनी अंकन्यः घटी घट्यः नदी नद्यः नदी नद्यः नगरी नगर्यः नगर्यः कर्तरी कर्तर्यः कर्तरी कर्तर्यः कोऽपि पठतु एकवारं लकी आं महोदय घटी घट्यः नदी नद्यः नगरी नगरयः कर्तरी कर्तर्यः
नगरी नगर्यः, कर्तरी कर्तर्यः। शोभन उत्तमम्, अग्रे चलामः। प्रश्न अभ्यासः। महोदय नाम वदतु। हाँ वदामि। आशीषा किमपि पृच्छति? कर्तरी अर्थं किं भवति महोदय? कैंची। कैंची। अस्तु। दूरवाणी दूरवाण्याः दूरवाण्याः दूरवाणी दूरवाण्यः। घटिः घट्यः नामोच्चारणम् अन्यमपि कर्तुं शक्नोति। अस्तु। लेखनी साधना तावत् नामोच्चारणं करोतु। साधना। आं महोदय। अभिनेत्री अभिनेत्र्यः। उत्तमं। नर्तकी गुञ्जन नर्तकी नर्तक्याः मार्जनी पीयूषः मार्जन्यः ध्यानं नास्ति यत्र न। मार्जनी मार्जन्यः। तरुणी ज्योत्सना तरुणी तरुण्यः द्रोणी प्रवीणः द्रोणी द्रोण्याः देवी साक्षी देवी देवी देव्याः अंकनी अंकनी वदतु अंकनी अंकन्याः नारी श्वेता नारी नार्यः वेल्लनी महोदय अहम् अवशिष्टः अस्मि। तो सर्वेषां जातं वदतु। एकवारं पुनः वदतु भवान्। वेल्लनी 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 वेलन्यः वेल्लनी वेल्लन्यः। वेल्लनी इत्युक्ते महोदय अत्र भवति न वेलन्। आम् पाकशालायां रोटिका निर्माणं भवति वृत्ताकारम्। अस्तु शोभनम्, अग्रे चलामः। प्रथमे चित्रे पश्यन्तु। पुष्पं पुष्पं। द्वितीये चित्रे पुष्पाणि पुष्पं पुष्पाणि पुष्पं पुष्पाणि। कंकणं कंकणं कंकणानि कंकणं कंकणानि। पुष्पं पुष्पाणि कंकणं कंकणानि। अस्तु अग्रे चलामः। फलं फलं। द्वितीये चित्रे पश्यन्तु। फलानि फलं फलानि। करवस्त्रं करवस्त्रं करवस्त्रं। करवस्त्राणि करवस्त्राणि करवस्त्रं करवस्त्राणि। अस्तु अग्रे चलामः। अभ्यासः।
फलं फलानि, वस्त्रं करवस्त्राणि, पुष्पं पुष्पाणि, वस्त्रं वस्त्राणि, पात्रं पात्राणि, फेनकं फेनकानि, कारयानं कारयानानि, फलं फलानि, शास्त्रं शास्त्राणि, मित्रं मित्राणि, व्यजनं व्यजनानि, वातायनं वातायनानि, द्वारं द्वाराणि, गृहं गृहाणि। अस्तु, अभ्यासः। नाम वदतु। नामोच्चारणं करोतु भगिनी। मुस्कान, द्वारं द्वारं द्वारा द्वारं द्वारणानि द्वारं द्वाराणि, द्वारं द्वाराणि नगरं साक्षी, नगरं नगराणि नगरं नगराणि, फलं ज्योत्सना, फलं फलानि प्रवीण, पुष्पं पुष्पम् अस्ति महोदय वाक्यं। पुष्पं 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 पुष्पाणि। फेनकं फेनकं, आशीष भैया, फेनकं फेनकानि। अस्तु अस्तु। गुंजन, शिष्ट अस्ति न, शिष्ट अस्ति। शस्त्रं शस्त्रं शस्त्राणि शस्त्रं शस्त्राणि, स्वेदकं स्वेदकं, स्वेदकानि। वाक्यं लक्की, वाक्यं वाक्यानि वाक्यं वाक्यानि। अग्रे चलामः। अत्र सर्वे पठितवन्तः। प्रथमे दिवसे तु सर्वे आसन् एव। अत्र वयं पठामः। अत्र सर्वे पश्यन्तु। अत्र अङ्गुलीनिर्देशं करोति। किं करोति? पश्यन्तु। सः बालकः दूरे अस्ति न? तर्हि दूरे अस्ति और एकः अस्ति। तर्हि सः बालकः कः बालकः? सः बालकः ते बालकाः। सः बालकः ते बालकाः। के बालकाः? ते बालकाः। के बालकाः? सर्वे वदन्तु। ते बालकाः। सः बालकः ते बालकाः। के बालकाः? ते बालकाः ते बालकाः। से बालकः, से नास्ति, अत्र पश्यतु। ते न दृश्यते किम्? स्पष्टं दृश्यते वा? आं महोदय। ते बालकाः।
ते बालकाः, के बालकाः, ते बालकाः। सः बालकः, ते बालकाः। अग्रे चलामः। सः बालकः, ते बालकाः, सः वैद्यः, ते वैद्याः, सः आरक्षकः, ते आरक्षकाः, सः अर्चकः, ते अर्चकाः, सः छात्रः, ते छात्राः, सः शिक्षकः, ते शिक्षकाः, सः बालकः, ते बालकाः, के बालकाः, ते बालकाः, के बालकाः, ते बालकाः। ते बालकाः। पूर्वं कोऽपि पठतु। सः बालकः उच्चारणं करोतु। हाँ। सः बालकाः ते बालकाः, सः वैद्यः ते वैद्याः, सः आरक्षकः ते आरक्षकाः, सः अर्चकः ते अर्चकाः, सः छात्रः ते छात्राः, सः शिक्षकः ते ते शिक्षकाः। मुस्कान् नाम ते शिक्षकाः। मुस्कान् नामोच्चारणं करिष्यति। इदानीम् अहं शब्दं वदामि, यथा एकवचनं वदामि। नायकः, नायकः यदा अहं वदामि तर्हि सर्वे वदन्तु। सः नायकः, ते नायकाः, सः नायकः, ते नायकाः, के नायकाः, ते नायकाः। एवं गणेशः, शिक्षकः, दिव्या। महोदय गणेशः का गौरवजी, संदीप महोदय किमपि वक्तुम् इच्छन्ति? आं महोदय। ये स्क्रीन् शेर् कः कुर्वन् अस्ति? अहमेव महोदय। तर्हि तत्र स्लैड् शो मध्ये गच्छतु, तर्हि एकमेकम् आगच्छति। एकमेकमेव अस्ति महोदय। एकमेकम् आगतम् अस्ति। तत् जातम्। अस्तु, तर्हि यदि फुल् स्क्रीन् करोति तर्हि इतोपि सम्यक् दृश्यते। स्लैड् शो तत्र आप्शन् दृश्यते उपरि एव। फाइल, एडिट, व्यू, इन्सर्ट्, फॉर्मेट्, स्लाइड्, अनन्तरं स्लैड् शो। स्लैड् शो अस्ति। स्लैड् शो एव अस्ति। कुत्र गच्छामि? स्लैड् शो मध्ये। आम्, स्लैड् शो मध्ये गच्छतु। अनन्तरं वदतु। तत् प्रथममेव करोतु, प्रथममेव। स्टार्ट् फ्रॉम फर्स्ट स्लाइड। चिन्ता नास्ति, आगतम्। इदानीं एरो भवति, एरो द्वारा आगच्छतु साक्षात्। राइट एरो द्वारा साक्षात् अग्रिमम् आगच्छतु। एवं। आगच्छति। शीघ्रं शीघ्रम् आगच्छति। आम्। अस्तु, धन्यवाद महोदय। आम्। अत्र पूर्वं गच्छतु, पूर्वम्। अत्रैव आसीत् न? आम्, अत्रैव आसीत्। इदानीं किञ्चित् सम्यक् प्रतिभाति। आं महोदय। गायकः, दिव्या। सः गायकः, ते गायकाः। चषकः, कोमल।
चषक ते चषकाः चमसः गणेश लक्की चमसः का चमसः सः चमसः ते चमसाः उत्तम सुधाखण्डः साधना सः सुधाखण्डः ते सुधाखण्डाः सर्वेषां जातं किम् न महोदय दन्तकूर्चः पीयूषः सः दन्तकूर्चः ते दन्तकूर्चाः वृक्षः गुंजन सः वृक्षाः ते वृक्षाः आसन्दः आशीषः महोदय शब्दं किं वर्तते? आसन्दः आसन्दः ते आसन्दाः मञ्चः मञ्चः सः मञ्चः महोदय क्या वाक्य था? मञ्चः शब्दः अस्ति मञ्चः सः मञ्चः सः मञ्चः ते मञ्चाः भारतीयः लक्ष्मी सः भारतीयः ते भारतीयाः कार्यालयः महोदय गणेश गणेश न वदति अस्तु अस्तु न अग्रे वदति चलामः न वदति चेत् आम्। अग्रे गच्छतु। हाँ भवती न उक्तवती न महोदय सर्वे वदतु प्रकोष्ठः प्रकोष्ठः सः प्रकोष्ठः ते प्रकोष्ठाः ते प्रकोष्ठाः के प्रकोष्ठाः ते प्रकोष्ठाः ते प्रकोष्ठाः अत्र पश्यन्तु सर्वे अत्र एकः अस्ति न जनः अङ्गुलीनिर्देशं करोति दूरे अस्ति न अतः सा बालिका सा बालिका सा का सा बालिका सा बालिका ताः बालिकाः सा बालिका ताः बालिकाः सा बालिका ताः बालिकाः काः बालिकाः ताः बालिकाः काः बालिकाः ताः बालिकाः ताः बालिकाः ताः बालिकाः ताः बालिकाः चिन्तयन्तु छात्रा अस्ति तर्हि किं भविष्यति सा छात्रा का छात्रा सा छात्रा सा छात्रा ताः छात्राः ताः छात्राः काः छात्राः ताः छात्राः ताः छात्राः ताः छात्राः अत्र पश्यन्तु सर्वे सा शिक्षिका ताः शिक्षिकाः सा वैद्या ताः वैद्याः सा आरक्षिका ताः आरक्षिकाः सा तंत्रज्ञा ताः तंत्रज्ञाः सा
महिला ताः महिलाः सा पाचिका ताः पाचिकाः सा ताः सा नायिका ताः नायिकाः सा सेविका ताः सेविकाः सा पाचिका ताः पाचिकाः सा रोटिका ताः रोटिकाः सा छुरिका ताः छुरिकाः। एवमेव आरम्भे कोऽपि पठतु। सम्पूर्णं महोदय। आम्। सा शिक्षिका ताः शिक्षिकाः सा वैद्या ताः वैद्याः सा आरक्षिका ताः आरक्षिकाः। महोदय स्क्रीन से न दृश्यते। महोदय स्क्रीन शेयर न दृश्यते। अस्तु, तावत् अन्ये वाक्यानि वदन्तु। सा ताः इति। महोदय स्क्रीन शेयर न दृश्यते। चिन्ता नास्ति, साक्षात् वदतु। सा बालिका ताः बालिकाः। अस्तु तादृशं वाक्यम्। सा उत्पीठिका ताः उत्पीठिकाः। उत्पीठिकाः, सम्यक्, उत्तमम्। उत्पीठिका। दिव्या भगिनी। अस्तु आं महोदय। सा ताः। सा छुरिका ताः छुरिकाः। सम्यक्, बहु उत्तमं। लक्ष्मी भगिनी। सा ताः। सा साटिका ताः साटिका। साटिकाः। अस्तु, साक्षी भगिनी। आं महोदय। वाक्यं सा ताः। सः माला सा माला सा ताः मालाः। सा माला ताः मालाः। आम्, सम्यक्, बहु उत्तमम्। आशीष महोदय। अस्तु महोदय। सा द्रोणी ताः द्रोणीः। ताः द्रोण्यः। तत्र द्रोणी इकारान्त शब्दः। अस्तु, अत्र आकारान्त इति वदामः। सा जननी ता जनन्यः। आम्, सम्यक्। लक्की भगिनी। आं महोदय। आम्, सा वदतु। तन्त्रज्ञा ताः तन्त्रज्ञः। ताः तन्त्रज्ञः, ज्ञाः। गुञ्जन भगिनी। आं महोदय। सा द्रोणी ताः द्रोण्याः। ताः द्रोण्यः। आकारान्त इति वदामः इदानीम्, अनन्तरम् इकारान्तं वदामः। दिव्या भगिनी, उक्तवती वा? नरेन्द्र महोदयः कः? सा महिला ताः महिलाः। सम्यक्। गौरव महोदय आगतवान् वा? महोदय अन्तर्जालीय समस्या काचित् आसीत्। अस्तु, चिन्ता नास्ति। इदानीं सा कुमारी ताः कुमार्यः।
सा नदी, ताः नद्यः, दन्कीकारान्तम्। आशीष महोदय भवानेव आरम्भं करोतु। नदी, ताः नद्या, सा गृहिणी, ता गृहिण्याः। ताः गृहिण्यः। दिव्या भगिनी। आम महोदय। सा ताः। सा पेटिका, ताः पेटिकाः। आम सम्यक्। श्वेता भगिनी। आम महोदय। सा जननी, ताः जनन्याः। ताः जनन्यः। गुंजन भगिनी। सा लेखनी, ता लेखन्याः। ताः लेखन्याः। पीयूष महोदय। सा भगिनी, ता भगिन्यः। आम लक्की भगिनी। सा तपस्विनी, ताः तपस्विन्यः। सम्यक्, बहुत्तमम्। प्रवीण जी। सा भवती, ताः भवत्याः। ताः भवत्यः। भवती भवत्यौ भवत्याः इति भवति। भवन्त्यः भवन्ति वा? अस्तु एकवारं पश्यामः। लक्की भगिनी। आम महोदय। सा ताः। सा देवी, ताः देव्यः। सम्यक्, बहुत्तमम्। नरेन्द्र इति नाम्ना आईडी अस्ति। नरेन्द्र महोदयः। अहं साधना अस्मि महोदय। साधना भगिनी वदतु। सा पुत्री, ताः पुत्रयः। ताः पुत्रयः। सम्यक्। इदानीं तानि, ते तानि। अस्तु, आगतं। गौरव जी पाठयतु भवान्। पुस्तकानि दृश्यन्ते महोदय। आम्, पुस्तकानि अपि आगच्छति। अस्ति। इदानीम् एकं पुस्तकम् अनन्तरं पुस्तकानि आगच्छति। द्वितीयं वारम् अनन्तरम्। इदानीम् आगतम्। एकमेकं करोतु। पूर्वं गच्छतु। अस्तु, तावत् वयं पश्यामः। तत् फलम्, तानि फलानि, तत् मन्दिरम्, तानि मन्दिराणि, तत् पत्रम्, तानि पत्राणि, तत् तानि इति। आशीष महोदय भवानेव आरम्भं करोतु। तत् तानि इति वाक्यद्वयम्। तत् तानि, तत् पुस्तकं, तानि पुस्तकानि। सम्यक्, तत् फलं, तानि फलानि। सम्यक्। तत् वस्त्रं, तानि वस्त्राणि। आम्, बहुत्तमम्। श्वेता भगिनी। तत् व्यजनं, तानि व्यजनानि। सम्यक्। साधना भगिनी। तत् फलं, तानि फलानि। आम्, सम्यक्। लक्की भगिनी। आम महोदय। तत् कङ्कणं, तानि कङ्कणानि। तानि कङ्कणानि। सम्यक्। प्रवीण जी। तत् मित्रं, तानि मित्राणि। सम्यक्। गुंजन भगिनी। तत् करवस्त्रं, तानि करवस्त्राणि। सम्यक्। पीयूष इति नाम्ना आईडी अस्ति। दिव्या भगिनी। तत् गृहं, तानि गृहाणि। सम्यक्। लक्ष्मी भगिनी। तत् पर्णं, तानि पर्णानि। सम्यक्। तत् पर्णं, तानि पर्णानि। अस्तु, इदानीं पर्यन्तं रसगोलकं नागतम्।
तत् रसगोलकं तानि रसगोलकानि। आम् अस्तु। इतोपि अग्रिमं किम् अस्ति गौरव महोदय? तत् तानि अभवत् महोदय। आम् समयः जातः वा इतोपि करणीयः वा? मन्ये समयः तु जातः एव अस्ति। भवत्येव अग्रे। अग्रिमः बिन्दुः का? कानि एते एताः एतानि। अस्तु अद्य कुर्मः वा श्वः यथा? अद्य तु नास्ति समयः, यतोहि तत्र अस्तु। गच्छति। तर्हि शान्तिमन्त्रेण। हाँ इदानीम् अस्माकं मध्ये आं महोदय। हाँ जी वदतु वदतु। न भवान् एव वदतु। अत्र मनीष महोदयाः सन्ति। स्वागतं श्रीमतां भवतां। नमो नमः। नमो नमः महोदय। नमो नमः महोदय नमो नमः। नमो नमः सर्वेभ्यो। भवन्तः कुत्र नमस्ते आसन् महोदय। अहं तु इदानीं प्रकोष्ठे एव अस्मि। आम् गौरवजी एकं गीतं प्रेषितं मया। गौरवजी आमां स्क्रीन् दर्शयितुं शक्यते वा? आं कथं न दर्शयामि। एकनिमिषम्। गीतं भवतु, तदनन्तरं शान्तिमन्त्रेण समापयामः। सन्दीप जी। कः का वा गातुं शक्यते? नो चेत् सन्दीप महोदयः एव, भवन्तः एव गायन्तु। सन्दीप महोदयः। महोदय गीतं न जानामि। गीतं कदापि रुचि एव न जाता। अस्तु अस्तु। तर्हि अहं प्रयत्नं करोमि महोदय। हाँ करोतु। मुनिवर विकसित कविवर विलसित मंजुल मंजूषा सुंदर सुरभासा अयि मातस्तव पोषण क्षमता मम वचनातीता सुंदर सुरभासा मुनिवर विकसित कविवर विलसित मंजुल मंजूषा सुंदर सुरभासा वेद व्यास वाल्मीकि मुनीनां कालिदास वानादि कवीनां पौराणिक सामान्य जनानां जीवनस्य आसा सुंदर सुरभासा मुनिवर विकसित कविवर विलसित मंजुल मंजूषा सुंदर सुरभासा श्रुति सुख निनदे सकल प्रमोदे स्मृति हित वरदे सरस विनोदे गतिमति प्रेरक काव्य विशारदे तव संस्कृति तेषा सुंदर सुरभासा मुनिवर विकसित कविवर विलसित मंजुल मंजूषा सुंदर सुरभासा नवरस रुचिलांकृति धारा वेद विषय वेदांत विचारा वैद्य व्योम शास्त्रादि विहारा विजयत धाराया सुंदर सुरभासा
मुनिवर विकसित कविवर विलसित मंजुल मंजूषा सुंदर सुरभासा सुंदर सुरभासा। उत्तमं। सम्यक् गीतवती श्वेता भगिनी। परन्तु इतोपि किञ्चित् धैर्येण यदा गायति तदा इतोपि वरम्। अत्र धैर्यं किञ्चित् आवश्यकम्। किं श्वेता भगिनी? आम् महोदय। गीते अस्मिन् धैर्यम् आवश्यकम्। मुनिवर विकसित कविवर विलसित मंजुल मंजूषा सुंदर सुरभासा। यदि मंद स्वरेण गायति तर्हि सम्यक्। भवत्याः स्वरः अपि सम्यक् अस्ति। अस्माकं तु वृद्धा अवस्था जाता अतः स्वरः सम्यक् न भवति। युवावस्थायामपि न आसीत् भो। बहु सम्यक्। तर्हि मनीष महोदय, हाँ वदतु। महोदय एक बार पुनः एक पंक्ति अहं गायामि। मुनिवर विकसित कविवर विलसित मंजुल मंजूषा सुंदर सुरभासा। शीघ्रमपि गातुं शक्यते, किन्तु यथा सन्दीप महोदयेन उक्तं शनैः किञ्चित् स्लोलि नहीं। अहमपि गातुं तत्र प्रयत्नं करोमि। गौरव महोदय अपि गास्यति। मुनिवर विकसित कविवर विकसित मंजुल मंजूषा सुंदर सुरभाषा। एवं गौरवजी। अहं तु एकमेव गीतं जानामि महोदय, ग्रामे नगरे समस्त राष्ट्रे रचयिम संस्कृत भवनम्। अन्यं गीतं न जानामि। हाँ अस्तु। न सा भगिनी अपि सम्यक् गीतवती। श्वेता भगिनी गीतवती न? हाँ श्वेता। आम् महोदय। एकाम् अन्तरां गायतु। नाम गीतस्य भागद्वयं। मुखं भवति अनन्तरम् अन्तरा आगच्छति। अन्तरां गायतु। किं महोदय अहं न। अन्तरा मन्ये तस्याः पार्श्वे लिपिबद्धं नास्ति भो। लिखितं नास्ति वा? हाँ लिखितं नास्ति। अस्तु बहु सम्यक्। श्वः आरभ्य गीतमिदं भविष्यति प्रतिदिनम् एकसप्ताहं यावत्। अद्य मम किम् अन्तर्जालीया समस्या काचित् अस्ति महोदय, अत एव भवद्भिः अहम् अद्य क्षन्तव्यः। अस्तु चिन्ता नास्ति। इदानीं मनीष महोदयानाम् आशीर्वचनं शृणुमः। धन्यवाद महोदय। अत्र इयं कक्षा अस्ति सा बहु समीचीना कक्षा अस्ति। अत्र भवन्तः वर्तन्ते तर्हि कक्षा समीचीना तु भविष्यति एव निश्चितं। तथापि अत्र ये छात्राः सन्ति ते संस्कृतविषये कथं शब्दानां प्रयोगः, कथं शुद्धः शब्दः सरलं वाक्यं कथं भवेत्, कथम् एतेषाम् उच्चारणं भवेत् इत्यस्य विषये अस्माकं ध्यानं वर्तते। वस्तुतः यथा अहं जानामि इयं कक्षा सम्भाषण कक्षा वर्तते। अतः अस्यां कक्षायां ये छात्राः समागताः सन्ति ते संस्कृतभाषायाः यदि प्रयोगं करिष्यन्ति तदा तेषां मुखे संस्कृतम् आगमिष्यति इति मम विश्वासः वर्तते। अत्र अधिकाः छात्राः आगच्छेयुः, ते संस्कृतं वदेयुः इति अस्माकं लक्ष्यं वर्तते। तो अन्ये ये छात्राः सन्ति ये इदानीं न सम्प्राप्ताः सन्ति तेपि अत्र आगच्छेयुः इत्यस्य कृते अस्माकमपि कर्तव्यं वर्तते। तथा ये छात्राः समागताः सन्ति तेषामपि कर्तव्यं वर्तते। ते स्वीयानि मित्राणि उद्बोधयन्तु, प्रेरयन्तु कि चलतु कक्षायाम् इयं संस्कृतकक्षा अस्ति। पश्यन्तु जनाः, इयं कक्षा निःशुल्का वर्तते, तथापि उपस्थितिः तु बहु समीचीना नास्ति। यत्र शुल्कं लगति तत्र छात्राः गच्छन्ति, संस्कृतम् एव पठितुं गच्छन्ति, परन्तु अत्र
कक्षा निःशुल्का वर्तते, तो छात्राणाम् अपि इदं महत् कर्तव्यं वर्तते। ते स्वीयानि मित्राणि प्रेरयन्तु, चलतु संस्कृतकक्षायां, पठतु संस्कृतं, लसतु संस्कृतं। यतोहि संस्कृतम् एव अस्माकं जीवनस्य आधारः वर्तते। तो अस्माकं कर्तव्यं वर्तते संस्कृतस्य संवर्धनाय, तस्य प्रचार प्रसाराय वयं तु सन्नद्धा एव स्मः। परन्तु ये छात्राः समागच्छन्ति, आयान्ति, तेषामपि किमपि उद्धारः भवेत्, किमपि संस्कृतम् आगच्छेत् इति लक्ष्यम् अस्माकं वर्तते। निश्चितमेव वयं सर्वे मिलित्वा यत् लक्ष्यं वर्तते तं पूरयितुं समर्थाः भवामः इति मम दृढीयान् विश्वासः वर्तते। अस्तु, इमानि वचांसि उक्त्वा अहं विरमामि। धन्यवादः महोदय। सर्वेभ्यो नमो नमः। बहु सम्यक्, बहु शोभनं मनीषजी। भवता दर्शनं जातम् अद्य, भवतां दर्शनं जातं। न दर्शनं न महोदय, किमपि कार्यमासीत्। इदानीं जनगणना चलति। जनगणना कार्येपि तत्र प्रशिक्षण कार्यक्रमः वर्तते, तत्रैव तु व्यस्तता वर्तते। अस्तु, यदा समयः प्राप्यते, यदा समयः मया प्राप्यते तदा अहं प्रयासं करोमि यत् प्रतिदिनम् आगमिष्यामि यत्र। संदीप जी, भवत्याः पुत्र्याः नाम किं वर्तते? बहु मध्ये मध्ये संस्कृतिः वा। भारतस्य प्रतिष्ठे द्वे, संस्कृतं संस्कृतिस्तथा। बहु सम्यक्, बहु सम्यक्। तर्हि मधुरं नाम वर्तते। नमस्ते। नमो नमः। नमो नमः। नमस्ते। इदानीं बर्हि क्षेत्रे एव भवतः प्रकोष्ठः वर्तते वा कुत्र? बर्हि मध्ये एव। अस्तु, समीचीनं वर्तते। अस्तु, इदानीं समाप्तं। तत्र मनीष महोदयाय एकं निवेदनं, यदा समयः अवसरः मिलति तदा आगच्छन्तु। न आगमिष्यामि महोदय। एकं महत् कार्यं वर्तते, तत् कार्यं कृत्वा अहं निश्चितं प्रतिदिनम् आगमिष्यामि। संदीप महोदय अपि तस्मिन् कार्ये एव संलग्नाः सन्ति, जनगणना कार्ये। आमाम् अस्मि। अस्तु अस्तु, तर्हि अस्तु महोदय, नमो नमः। शुभरात्रि। शान्तिमन्त्रेण समापयामः। मुस्कान्। अस्तु अस्तु महोदय। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। अस्तु, बहु सम्यक्। नमो नमः। विरमामि। शुभरात्रि। सर्वेभ्यो नमो नमः। सर्वेभ्यो नमो नमः। शुभरात्रि। शुभरात्रि। श्वः मिलामः, पुनर्मिलामः।